मंडळी जय श्रीराम. आपल्या सर्वांचं आपल्या ओम चैतन्य उपासना केंद्र वावरे या यूट्यूब चॅनलमध्ये सहर्ष स्वागत आहे. श्री लक्ष्मीनारायण हृदय स्तोत्रम हे एक अतिशय दुर्लभ असे स्तोत्र आहे. आपल्या मनातील सर्व मनोकामना पूर्ण करण्यासाठी, तसेच आपल्याला अतुलनीय राजवैभव, स्थिर लक्ष्मी, विपुल कीर्तिलाभ प्राप्त होण्यासाठी, सर्व मनोकामना पूर्ण होण्यासाठी हे स्तोत्र नित्यपठन केल्याने त्याचा खूप फायदा होतो. त्याचबरोबर आपण प्रत्येक शुक्रवारी रात्रीच्या वेळी या स्तोत्राचे 5 वेळा पठण केले असता, 5 पाठ केले असता आपल्या सर्व मनोकामना पूर्ण होतात. आपल्याला उत्तम प्रकारे आरोग्य लाभावं, तसेच लक्ष्मीवाण व ऐश्वर्यसंपन्न होण्यासाठी या स्तोत्राचे पठण करणे खूप महत्त्वाचे मानलेले आहे. आपल्याला अर्थप्राप्ती व्हावी, आपल्याला ऋणमुक्ती व्हावी या उदात्त दृष्टिकोनातून हे स्तोत्र, अतिशय दुर्मिळ असे स्तोत्र आपण घेतोय. आपण सर्वांनी लक्षपूर्वक श्रवण करावे. विनियोगाः ओम अस्य श्री लक्ष्मीनारायण हृदय स्तोत्रस्य भार्गव ऋषि अष्टपादिनाना छन्दांसि श्री लक्ष्मीनारायण देवता ओम श्रीं बीजं ह्रीं चक् नमः शक्तिः ऐं नारायणो कीलकं श्री लक्ष्मीनारायण देवता प्रीत्यर्थं पाठे विनियोगाः करण्यास ओम श्रीं नारायणा परं ज्योति अंगुष्ठाभ्यं नमः ओम ह्रीं नारायणा परं ब्रह्म तर्जनीभ्यं नमः ओम नमो नारायणा परो देव मध्यमाभ्यं नमः ओम श्रीं नारायण परो ध्येयः अनामिकाभ्यं नमः ओम ह्रीं नारायण परं धामं कनिष्काभ्यं नमः ओम ऐं नारायण परो धर्माकृतपृष्ठाभ्यं नमः हृदयादिनाशाः ओम श्रीं नारायण परं ज्योति हृदयाय नमः ओम ह्रीं नारायण परं ब्रह्मशीर्षे स्वाहा ओम ऐं नारायण परो देवशिखाय वषट् ओम श्रीं नारायण परो ध्येयः कवचाय हुं ओम ह्रीं नारायण परं धाम नेत्राय वषट् ओम ऐं नारायण परो धर्मा अस्त्राय फट् ध्यानं हस्तद्वयेन कमले धारयन्तीं स्वलीलया हार्णुभरसंयुक्तां लक्ष्मीं देवी विचिन्तये उद्यदित्यसङ्काशं पीतवासनमच्युतं शङ्खचक्रदापाणिं ध्याये लक्ष्मीपतिं हरिं मूलमन्त्राः ओम नमो नारायणाय ओम श्रीं ह्रीं ऐं महालक्ष्मे कमलधारिणे सिंहवाहिने स्वाहा ओम नमो नारायणाय नारायण हृदयम् ओम नारायणा परं ज्योतिरात्मा नारायणः परा नारायणा परं ब्रह्म नारायण नमस्तुते नारायणा परो देवो दाता नारायणा परः नारायणास्परो धाता नारायण नमस्तुते नारायणा परं धाम ध्यानं नारायणा परं नारायण परो धर्मो नारायण नमस्तुते नारायणा परो वैद्यो विद्या नारायण परा विश्वं नारायण साक्षन्नारायण नमस्तुते नारायणाद्भिर्जातो नाजातो नारायणशिवा नातो नारायणादिन्द्रो नारायण नमस्तुते रविन्नारायणं तेजश्चान्द्रं नारायणं सहमः वनिन्नारायण साक्षान्नारायण नमस्ते नारायण उपास्य स्यात् गुरुन्नारायण पराः नारायण परो बोधो नारायण नमस्ते नारायणः फलं मुख्यं सिद्धिर्नारायण सुखं सेव्यो नारायण शुद्धो नारायण नमस्ते नारायणस्त्वमेवासि भक्तानां हृदि संस्थिता प्रेरका प्रीयमाणानां त्वया प्रेरितमानसा त्वदाज्ञां शिरसा धृत्वा जपामि जनपावनां नानापोषणमार्गाणां भावहृद्भावबोधकाः भावार्थकृतभावभूतो भावसौख्यप्रदो भव त्वन्माया मोहितमेश्वं त्वये परिकल्पितं त्वधिष्ठानमात्रेण सैव सर्वार्थकारिणी त्वमेव ता पुरस्कृत्य मम कामान् समर्पय न मे त्वदन्यस्त्रातास्ति त्वदन्य हि दैवतं त्वदन्यन्न हि जानामि पालकं पुण्यरूपकं यावत् सांसारिको भावो मनस्थो भावनात्मका तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो पापीनां हेमेवाग्रयं दयालूनां तमग्रणीः दैन्यो मदन्योऽस्ति तौ कोऽत्र जगत्त्रये त्वयाप्यहं न सृष्टचेन्न स्यात् तव दयालुता आवयो नैव सृष्टचेत् दोषदस्य वृतोदयाः पापसङ्गपरिक्रान्ता पापात्मा पापरूपदृक् त्वधन्या कोऽत्र पापेभ्यस्त्राता मे जगति तले त्वमेव माता च पिता त्वमेव बन्धु च सखा त्वमेव विद्या च गुरुस्तमेव त्वमेव सर्वं मम देव लक्ष्मीहृदयं वन्दे लक्ष्मीं परशिवमयीं शुद्धजाम्बूनदाभां तेजोरूपा कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनकं कुलिशं हेमपद्मं ददानं आद्यां शक्तिं सकलजननीं विष्णुवामाङ्कसंस्थां
श्रीमत्सौभाग्यजन्यं सौम्यीं लक्ष्मी सनातनीं सर्वकामफलवाप्तिः साधनैकसुखावहं स्मरामि नित्यं देवेशि त्वया प्रेरितमानसा त्वदज्ञां शिरसा धृत्वा भजामि परमेश्वरीं समस्तसम्पत्सुखदां महाश्रियं समस्तसौभाग्यकरीं महाश्रियं समस्तकल्याणकरीं महाश्रियं भजाम्यहं ज्ञानकरीं महाश्रियं विज्ञानसम्पत्सुखदां सनातनीं विचित्रवाग्भीतिकरी मनोहराम् अनंत सम्मोद सुखप्रदायिनीं नमाम्यं भूतकरीं हरिप्रियां समस्तभूतान्तरसंसितात्मं समस्तभोक्तृश्वरि विश्वरूपे तन्नासी यत्वद्व्यक्तिरिक्तवस्तु त्वत्पादपद्मं प्रणमाम्यं श्री दारिद्र्यं दुःखोगतमोपहन्त्रे त्वत्पादपद्मं मयि सन्निधस्त्व दीनार्तिविच्छेदनहेतुभूते कृपाकटाक्षैर्विषिच्यमाश्री अम्ब प्रसीद करुणासुदयार्द्रदृष्ट्या मां त्वत्कृपाद्रविणं गेहमिमं कुरुष्व आलोकय प्रणतहृद्गतं शोकहन्त्रे त्वत्पादपद्मयुगलं प्रणमाम्यहं श्री शान्ते नमस्तु शरणागतरक्षणाय कान्ते नमस्तु कमनीयगुणाश्रयाय शान्ते नमस्तु दुरितक्षयकारणाय धात्रे नमस्तु धनधान्यसमृद्धिदाय शक्ते नमस्तु शशिशेखरसंस्तुताय रक्ते नमस्तु रजनीकरसोदराय भक्ते नमस्तु भवसागरतारिकाय मत्ते नमस्तु मधुसूदनवल्लभाय लक्ष्मे नमस्तु शुभलक्षणलक्षिताय सिद्धे नमस्तु शिवशुद्धपूसुपूजिताय धृते नमस्त्वमितदुर्गतिवज्जनाय गत्ते नमस्तु वर्षद्गतिदायिकाय दिव्ये नमस्तु दिविदेवनार्चिताय भूते नमस्तु भुवनार्तिविनाशनाय दात्रे नमस्तु धरणिधरवल्लभाय षड्पुष्टे नमस्तु पुरुषोत्तमवल्लभाय सुतिभद्रारिद्रविदुःखन्द्रे नमस्तु ते सर्वभयापहन्त्रे श्रीविष्णुवक्षस्थलसंस्थिताय नमो नमः सर्वविभूतिदाय जयतु महालक्ष्मी लक्षणालङ्कृताङ्गी जयतु पद्मा पद्मासद्माभिवन्द्या जयतु विद्या विष्णुवामाङ्कसंस्था जयतु सम्यक् सर्वसम्पत्करी श्री जयतु देवी संगाभिपूज्या जयतु भद्रा भार्गवी भाग्यरूपा जयतु नित्या निर्मलज्ञानवेद्या जयतु सत्या सर्वभूतान्तरस्तदा जयतु रम्या रत्नगर्भान्तरस्था जयतु कान्ता कान्तिमद्भासिताङ्गी जयतु शान्ता शीघ्रमागच्छ सौम्ये यस्या कलायां कमलद्भवाया रुद्रश्च शक्रप्रमुखाश्च देवाः जीवन्ति सर्वा अपि शुक्रशक्तयस्थाः प्रभुत्वमाप्ता परमायुषस्ते लिलेखनिखिले विधिर्मम लिपि विसृज्यान्तरं त्वया विलिखितमेतदिति तत्फलप्राप्ते तदनन्तरं फले स्फुटं कमलव्यासिनीं श्रीरमां समर्पय समुद्रिकां सकलाभ्यसंसूचिकां कलया ते यथा देवी जीवन्ति सचराचरा यथा सम्पत्करी लक्ष्मी सर्वदा सम्प्रसीद मे यथा विष्णुर्ध्रुवो नित्यं स्वकलां सन्निवेशेत् तथैव स्वकलां लक्ष्मीर्मयि सम्यक् समर्पय सर्वसौख्यप्रदे देवी भक्तानां भयप्रदे अचलां कुरु यत्नेन कलां मयि निवेशितां मुदास्तां मद्भाले परमपदलक्ष्मी स्फुटकला सदा वैकुण्ठश्रीर्निर्वसतु कला मे नयनयोः वसेत् सत्ते लोके मम वचसि लक्ष्मीर्वरकला श्रिया श्वेतदीपे निवस्तु कला मेस्तु करयो तावन्नित्यं ममाङ्गेषु क्षीराब्दो श्रीकला वसेत् सूर्यचन्द्रमसो यावद्यावल्लक्ष्मीपति श्रियाः सर्वमङ्गलसम्पूर्णा सर्वैश्वर्यसमन्विता आद्यादि श्रीमहालक्ष्मीस्त्वत् कलामयी तिष्ठतु अज्ञानतिमिरं हन्तुं शुद्धज्ञानप्रकाशका सर्वैश्वर्यप्रदामेस्तु त्वत्कलामयी संस्थिताः अलक्ष्मीं हर्तु क्षिप्रं तमसूर्यप्रभायता वितनोतु मम श्रेयस्त्वत् कलामयी संस्थिताः ऐश्वर्यं मङ्गलोत्पत्तिस्त्वत् कलायां निधीयते अहं तस्मात् कृतोऽर्थोऽस्मि पात्रमद्य स्थिते त्वयि बहुधावेशभाग्योऽहं भाग्यवानस्मि भार्गवी त्वत्प्रसादात् पवित्रोऽहं लोकमातर्नमस्तुते पुनासि मां त्वं
कलये समागच्छ ममाग्रतस्त्वं परं पदं श्रीर्भवसु प्रसन्नात् मयच्युतेन प्रसादि लक्ष्मीः श्रीवैकुण्ठसीते लक्ष्मी समागच्छ ममाग्रताः नारायणेन सह मा कृपादृष्ट्या विलोकया सत्यलोकस्थिते लक्ष्मीस्त्वं समागच्छ सन्निधिं वासुदेवेन सहिता प्रसीद वरदा भव श्वेतदीपस्थिते लक्ष्मी शीघ्रमागच्छ सुब्रते विष्णुना सहिते देवी जगन्माता प्रसीद मे क्षीराम्बुधिस्थिते लक्ष्मी समागच्छ समाधवे तत्कृपादृष्टि सुधया सततं मां विलोकय रत्नगर्भस्थिते लक्ष्मी परिपूर्णहिरण्मयीं समागच्छ स्थित्वाशु पुरतो मम स्थिरा भव महालक्ष्मीर्निश्चला भव निर्मले प्रसन्ने कमले देवी प्रसन्नहृदया भवे श्रीधरे श्रीमहाभूते त्वदन्तस्थे महानिधिं शीघ्रमुद्धृत्य पुरता प्रदर्शय समर्पय वसुन्धरे श्रीवसुदे वसुदोग्ध्री कृपामये तत्कुक्षीगत सर्वस्वं शीघ्रं मे सम्प्रदर्शय विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वद्गर्भगतगेमादीन् सम्प्रदर्शय दर्शय रसातलगते लक्ष्मी शीघ्रमागच्छ मे पुनः न जाने परमं रूपं मातर्मे सम्प्रदर्शय अविर्भव मनोवेगात् शीघ्रमागच्छ मे पुरा मामस्स बहिरीहेत्युक्त्वा कामगौरीं लक्ष्माम् देवी शीघ्रं समागच्छ धरणीगर्भसंस्थिते मातस्त्वद्भृत्यो भृत्यो अहं मृगये त्वां कुतूहलातो उत्तिष्ठ जागृही त्वमे समुत्तिष्ठ जागृही अक्षयान् हेमकलशान् सुवर्णेन सुपूरितान् निक्षेपान् मे समाकृष्य समधृत्य ममाग्रता समुन्नतानां भूत्वा समादेहि धनान्तरात् मत्सन्निधिं समागच्छ मदाहितकृपारसात् प्रसीद शेषां दोग्धी लक्ष्मीर्मे नयनाग्रता अत्रोपविश्य लक्ष्मीस्त्वं स्थिरा भव हिरण्मयी सुस्थिरा भव सम्प्रीत्या प्रसीद वरदा भव आनीय त्वं देवी तथा देवी निधिं मे सम्प्रदर्शय अध्यक्षणेन सहसा दत्त्वा संरक्षं मा सदा मयि तिष्ठ तथा नित्यम् एतेन्द्रादिषु तिष्ठसि अभयं कुरु मे देवी महालक्ष्मीर्नमस्तुते समागच्छ महालक्ष्मी शुम्भजाम्बूनप्रभे प्रसीद पुरता स्थित्वा प्रणतं मां विलोकय लक्ष्मीर्भुगतां वहासि यत्र यत्र हिरण्मये तत्र तत्र सीता त्वं मे तव रूपं प्रदर्शय क्रीडसे बहुधा भूमौ परिपूर्णहिरण्मयीं मामूर्धनि ते हस्तमौलिलम्बितं पर्पय फलदभाग्योदये लक्ष्मी समस्तपूर्वासिनी प्रसीद मे महालक्ष्मी परिपूर्णमनोरथे अयोध्यादिषु सर्वेषु नगरेषु समाश्रिते वैभवैर्विविधैर्युक्ता समागच्छ बलान्विते समागच्छ ममाग्रे भव सुस्थिरा करुणारसनिश्चन्दं नेत्रद्वयविलासिनी संविधस्त्वमालक्ष्मीस्त्वत् पाणिममस्तके करुणासुदया मां त्वमभिषिच्य स्थिरीकुरु सर्वराजगृहे लक्ष्मी समागच्छ मदान्विते स्थित्वाशु पुरतो मेद्य रसयादेनाभयं कुरु सादरं मस्तके हस्तं मम त्वं कृपायार्पय सर्वराजगृहे लक्ष्मीस्त्वत् कलामयी तिष्ठतु आद्यादि श्रीमहालक्ष्मी विष्णु वामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूप रक्षं मां शरणागतं प्रसीद मे महालक्ष्मी सुप्रसीद महाशिवे अचलां भव सम्प्रीत्या सुस्थिरा भव मद्गृहे यावत् तिष्ठन्ति वेदाश्च यावत् मन्नां तिष्ठति यावद्विष्णुश्च यावत् त्वं तावरं कुरु कृपामयि चान्द्रीकला यथा शक्ले वर्धते सा दिने दिने तथा दया देवयेव वर्धतां विवर्धताम् यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह योगिनां हृदये नित्यं यथा तिष्ठसि विष्णुनां तथा मद्भवने तिष्ठं स्थिरं श्रीविष्णुना सह नारायणस्य हृदये भवति यथास्ते नारायणोऽपि तवृत्कमले यथास्ते नारायणस्त्वमपि नित्यभूमौ तदेव तोतिष्ठा हृदि ममापि दयावती श्रीः विज्ञानवृद्धिं हृदयं कुरुं श्री सौभाग्यवृद्धिं कुरु मे गृहे श्री दयासु वृद्धिं कुरुतां मयि श्री
सुवर्णवृद्धिं कुरु मे गृहे श्री न मां त्यज्येथा शीतकल्पवल्ली सद्भक्तचिन्तामणिं कामधेनु विश्वस्य मातर्भव सुप्रसन्नाः गृहे कलत्रेषु च पुत्रवर्षेः आद्यादिमाये त्वमजाण्डबीजं तमेव साकार निराकृतिस्त्वं त्वया द्रुताब्जा च भवाण्डसङ्गा चित्रं चरित्रं तौ देवी विष्णो ब्रह्मा रुद्रादयो देवा वेदाशापि न शक्नुयो महिमानं तव स्तोतुं मन्दोऽहं शक्नुयां कथम् अम्ब त्वत्सत्त्ववाक्यानि सुप्तानि यानि च तानि स्वीकुरु सर्वज्ञे दयालुत्वेन सादरं भवतीं शरणं गत्वा कृतार्था स्युः प्रार्थना हति सञ्चिन्त्यं मनसा मामहं शरणं व्रजे अनन्तान् नित्यसुखीनस्तद्भक्तास्तवपरायणा इति वेदप्रमाणाद्भिः देवी मा शरणं व्रजे इव प्रतिज्ञा मद्भक्ता न नशन्त्विति वै क्वचित् इति सचिन्त्यमनसा प्राणान् सन्धारयाम्यहम् त्वदधीनस्त्वं मातस्त्वत् कृपां मयि विद्यते यावत् पुंसम्पूर्णकामः स्यां तावद्देहि दयानिधे क्षणमात्रं न शक्नोमि जीवितुं तत्कृपां विना न जीवन्ति इह जलजा जलं यत्वा जलग्रहा यथा हि पुत्रवात्सल्यजननीं प्रस्नुतस्तनीं वस्तत्वरीमागत्य सम्प्रीणयति वत्सलाः यदि स्यां तव पुत्रोऽहं माता त्वमेरि मामको दयापयोदरस्तन्य सुधाभिरभिषञ्चि माम् ॐ मृग्यो न गुणलेशोऽपि मयि दोषैकमन्दिरे पुंसूनां वृष्टिबिन्दूनां दोषाणां च मे मितिः पापीनां हेवाग्रयो दयालूनां तमग्रणी द्वयनियो मध्यनस्तु तव कालरात्रे कोत्र जगत्रेः अविधिनाहं न सृष्टिजन्म ह्यातौ दयालुता आमयो वा न सृष्टेद्दोषधस्य वृथोदयाः कृपां मदग्रजां किं ते अहं किं वा तदग्रजा विचार्य देहि मे वित्तं तव देवी दयानिधे माता पिता त्वं गुरु सद्गतिः श्री त्वमेव सञ्जीवनहेतुभूताम् अन्यत्र मन्ये जगदेकनाथे त्वमेव सर्वं मम देवी सत्यम् आद्यादिलक्ष्मीर्भः सुप्रसन्ना विशुद्धविज्ञान सुखेकद्रोग्धी अज्ञानहन्त्री त्रिगुणातिरिक्ता प्रज्ञाननेत्री बहु सुप्रसन्नाः अशेषवाग्जाड्यमलापहन्त्र नवं स्पष्टस्वाक्यदायिनी ममेह जीवाग्रं सुरङ्गानर्तकी बहु प्रसन्ना वदने च मे श्री समस्तसम्पत्सु विराजमाना समस्तेजश्च विभासमाना विष्णुप्रिये त्वं मां दीप्यमाना भागदेवतां मे वदने प्रसन्नाः सर्वार्थदा सर्वजगत्प्रसूतिः सर्वेश्वरी सर्वभयापहन्त्रीः सर्वोन्नताः त्वं सुमुखी भवषि हिरण्मयीं मे नयन प्रसन्ना सर्वप्रदर्शे सकलार्थदे त्वं प्रभासुलवन्यवृद्धया प्रदोग्धीः सुवर्णदे त्वं सुमुखी भवषि हिरण्मयीं मे नयने प्रसन्नाः समस्तविघ्नोविनाशकारिणी समस्तभक्तोद्धारणे विचक्षणाः अनन्तसौभाग्यसुप्रदायिनी हिरण्मयीं मे नयने प्रसन्ना देवी प्रसीद दैनीयतमायं ब्रह्मा देवादिनेवनाथं भवदेव गणाभिवृन्दे प्रीत्या मम मातस्तथैव भवसन्निहितां दृशोर्मे प्रीत्या समं मम मुखे भवसुप्रसन्नाः मां वत्सवै भैरभय दानकुरोर्पितस्ते मीलो ममेति मयि दीनदयानुकम्पे मातु समर्पय मुदा करुणाकटाक्षं माङ्गल्यबीजमिहनां सृजन्मघाताः ॐ माङ्गल्यबीजमिहना सृजन्ममाताः कटाक्षा इह कामदृक्तौ मनस्तु चिन्तामणि करासरतरु सदा नवनिधिस्त्वं मे विन्द्रे भवेत्तव दयारसोः मम रसायनं चान्वहं मुखं तव कलानिधिर्विदस्य विदवाञ्छितार्थादप्रदम् यथा रसस्पर्शनतोऽस्योऽपि सुवर्णता स्यात् कमले तथा च
कटाक्षसंस्पर्शेनेतो जनानाम् अमङ्गलानपि मङ्गलत्वं देहीति नासीति वचा प्रविशाद भीतिरमे त्वां शरणं प्रपद्ये अतः सदान्यस्मिन् भय प्रदात्वं सहेव पत्यामयि सनिदेहि कल्पद्रुमेण मणिनां सहिता सुरम्यां श्रीस्ते कलामयी रसेन आस्तां यतो मम च दृक् शीर्षपाणिपाद स्पृष्टा सुवर्णवपुस्ता स्थिरजङ्गमा स्युः अद्यादिविष्णोदशीर्धर्मपत्नी त्वमेव पत्याः मयि सन्निधेहि अद्यादिलक्ष्मीहृदयं तदनुग्रहे पदे पदे मे निदर्शनं स्यात् अद्यादिलक्ष्मीहृदयं पठेद्ध्यां स राज्यलक्ष्मीमचलां तनोति महादरिद्रोऽपि वैद्मनाढ्या मुत्वं त्वन्दवन्दे श्रीमोस्तीर्तां प्रयाति नारायण हृदयं ओं नारायणा परं ज्योति ज्योतिरात्मा नारायणा परं नारायणा परं ब्रह्म ज्योतिर्नारायण नमस्तुते नारायणा परो देव दाता नारायणा पराः नारायणा परो धाता नारायण नमस्तुते नारायणा परं नाम ध्यानं नारायणा परं नारायणा परो धर्मो नारायण नमस्तुते नारायणा वे परो वेद्यो विद्या नारायणा पराः विश्वन्नारायण साक्षात् नारायण नमस्ते नारायणाद्वितीर्जातो जातो नारायण शिवा जातो नारायणादिन्द्रो नारायण नमस्ते रविन्नारायण तेजचान्द्रं नारायणं सह वनिन्नारायण साक्षन्नारायण नमस्ते नारायण उपास्या सद्गुरुन्नारायणा परा नारायणा परो बोधो नारायण नमस्ते नारायणा फलं मुख्यं सिद्धिन्नारायणा सुखं सेव्यो नारायणा शुद्धो नारायण नमस्तुते नारायणास्त्वमेवासि भक्तानां हृदि संस्थिता प्रेरका प्रेयमाणानां त्वयाः प्रेरितमानसाः त्वदज्ञां शिरसा धृत्वा जपामि जनपावनां नानोपासनमार्गाणां भावृधाबोधकाः भावार्थकृतभावभूतो भावसौख्यप्रदो भव त्वन्मायामोहितं विश्वं तयैव परिकल्पितं त्वद्दिष्टानमात्रेण सेव सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्पय न मे त्वदन्यस्त्रातातिः त्वदन्यत्र हि दैवतं त्वदन्यन्न हि जानामि पालकं पुण्यरूपकं यावत् संसारिको भावो मनस्थो भावनात्मकाः तवेत् सिद्धिर्भवेत् साध्या सर्वदा विभो पापी नाम हे बन्द हेमावग्रयं दयालुनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तौ कोऽत्र जगत्त्रये त्वयाप्यहं न सृष्यन्नं स्यात् तौ दयालुताः आमयो नैव सृष्यचेदुषशवृतोदयाः पापसङ्गपरिक्रान्ता पापात्मा पापरूपधृक् त्वदन्या कोऽत्र पापेभ्यस्त्राता मे जगतितले त्वमेव माता च पिता त्वमेव बन्धु च सखा त्वमेव विद्याद्रमणं च त्वमेव सर्वं मम देवदेवो फलश्रुतिः प्रार्थनादशकं चैव मूलाष्टकं उदाहृतं या प्रणेषु या नित्यं तस्य लक्ष्मी स्थिरा भवेत् यस्य स्मरणमात्रेण तुष्टा स्याद् विष्णुवल्लभः तस्याभीष्टं ददत्यासु तं पालयति पुत्रवत् श्रीलक्ष्मीनारायण हृदय स्तोत्रम संपूर्णम। लक्ष्मी माता की जय, लक्ष्मी माता की जय, लक्ष्मी माता की जय। आपणा सर्वांना विनंती आहे, आपण सर्वांनी आपल्या ओम चैतन्य उपासना केंद्र वावरिरे या यूट्यूब चॅनलला सबस्क्राईब करा, लाईक करा, शेअर करा, बेल आयकॉनचे बटन दाबायला विसरू नका। त्याचबरोबर हे अतिशय दुर्मिळ असे स्तोत्र आपल्या जवळच्या व्यक्तींनाही पाठवा। निश्चितपणे त्यांच्यावर सुद्धा लक्ष्मी मातेची कृपा होऊन ऋणमुक्ती होण्यासाठी मदत होणार आहे, आर्थिक लाभ होणार आहेत। प्रत्येकाने या व्यवस्थेशी आपण या व्यवस्थेचा स्तोत्रांचा अनुभव घ्यावा, अशा पद्धतीनं जास्तीत जास्त लोकांपर्यंत हे स्तोत्र पोहोचवण्याची जबाबदारी आपली सर्वांची आहे। सर्वांनी दररोज एक वेळा हे स्तोत्र श्रवण करावे। प्रभू सियावर रामचंद्र की जय, महालक्ष्मी माता की जय, श्री भगवान विष्णु महाराज की जय। जय जय रघुवीर समर्थ, जय जय सद्गुरु समर्थ।